सर्वेभ्यः नमो नमः। अद्य ओडिशा राज्य मुक्त विश्वविद्यालय पक्षतः सर्वेषां कृते मम प्रणतितति। मम नाम नवकुमार पंडा। अहं ओडिशा राज्य मुक्त विश्वविद्यालयस्य संस्कृत विभागस्य सहायकाचार्य। अद्य भारतीय दर्शनशास्त्रस्य चिन्तनम् इति शीर्षक विषये आभासी माध्यमेन अहम् उपस्थापयामि। प्रथमतः दर्शनं दृश् धातु करणे ल्युट् प्रत्ययेन दर्शन शब्द निष्पद्यते, परन्तु दर्शनशास्त्र दर्शनं शब्द दृश्यते, ज्ञायते, विचार्यते परमतत्त्वम् अनेन इति दर्शनं। परन्तु आङ्ग्लभाषाया दर्शनं नाम फिलोसफी। तर्हि फिलोसफी शब्दः फिलः सफी अनयोः सम्मिश्रेण फिलसि शब्द निष्पद्यते। फिल नाम अनुराग, सफी नाम विद्यार्थक, अनयोः सम्मिश्रेण विद्यानुराग इति शब्द निष्पद्यते। परन्तु भारतीय दर्शनं षडास्तिक नास्तिक भेदेन द्विविधं। षडास्तिक दर्शनं नाम न्याय दर्शनं, वैशेषिक दर्शनं, सांख्य दर्शनं, योग दर्शनं, मीमांसा दर्शनं, वेदांत दर्शनं। अपरतः षण्नास्तिक दर्शनं नाम चार्वाक दर्शनं, जैन दर्शनं, बौद्ध दर्शनं। परन्तु बौद्ध दर्शन मध्ये चत्वारः सम्प्रदायाः परिलक्ष्यन्ते। ते तु वैभाषिक सम्प्रदायः, सौत्रान्तिक सम्प्रदाय, योगाचार सम्प्रदाय, माध्यमिक सम्प्रदाय। परन्तु षडास्तिक दर्शनं षण्नास्तिक दर्शनं सम्मिश्रेण द्वादश संख्यक भारतीय दर्शनशास्त्रं प्रति। परन्तु न्याय वैशेषिक दर्शन मध्ये समानतन्त्रता अस्ति। यदा न्याय वैशेषिक न्याय दर्शने प्रणेता भवति महर्षि अक्षपाद गौतम, परन्तु वैशेषिक दर्शने प्रणेता भवति महर्षि कणाद। न्याय दर्शने प्रमाणं चतुर्विधं, वैशेषिक दर्शने प्रमाणं द्विविधम्। अपि च न्याय दर्शने षोडश पदार्थाः सन्ति, परन्तु वैशेषिक दर्शने सप्त पदार्थाः। एवं च न्याय दर्शनस्य अन्य नाम भवति, नामान्तरं भवति आन्मुखिकी, परन्तु वैशेषिक दर्शनस्य नामान्तरं भवति उल्लुक। अपि च न्याय दर्शने प्रमुख सिद्धान्तरूपेण आरम्भवादः, परन्तु वैशेषिक दर्शने प्रमुख सिद्धान्त परमाणुवादः। न्याय दर्शने मोक्षस्य नामान्तरम् अपवर्ग, अपि च वैशेषिक दर्शने मोक्षस्य नामान्तरं निःश्रेयसः। तदनन्तरं यदा सांख्ययोगमध्ये अपि समानतन्त्रमस्ति, यदा श्रीमद्भगवद्गीतायामपि उक्तं सांख्ययोग पृथग् बाला न प्रवदन्ति पण्डिता। सांख्यदर्शने अपि प्रमाणं त्रिविधं, योगदर्शने प्रमाणं त्रिविधं। यदा सांख्यदर्शने पञ्चविंशति संख्यक तत्त्वानि सन्ति, योगदर्शने अपि षड्विंशति संख्यक तत्त्वानि सन्ति। अतिरिक्त तत्त्वरूपेण केवलम् ईश्वरः। यदा ईश्वरं लक्षणं वदिष्यामि, क्लेश कर्म विपाकाशय परामृष्ट पुरुष विशेषः ईश्वरः। पुनश्च सांख्यदर्शने मोक्षस्य नामान्तरं कैवल्यं, केवलस्य भाव कैवल्यं, परन्तु योगदर्शने मोक्षस्य नामान्तरं समाधि। तदनन्तरं मीमांसा दर्शने पूर्वमीमांसा नाम जैमिनीकृत मीमांसा दर्शनम्, उत्तरमीमांसा नाम वेदांत दर्शनं, महर्षि व्यासदेवकृत वेदांत दर्शनं। मीमांसा दर्शने जैमिनीकृत मीमांसा दर्शने त्रय सम्प्रदायाः परिलक्ष्यन्ते। ते यथा कुमारिल भट्ट महोदयेन कृतं भट्ट सम्प्रदाय, प्रभाकर मिश्र महोदयेन कृतं प्रभाकर सम्प्रदाय, मुरारी मिश्र महोदयेन कृतं मुरारे सम्प्रदाय। पुनश्च भट्ट सम्प्रदाये प्रमाणं षड्विधं, प्रभाकर सम्प्रदाय मते प्रमाणं पञ्चविधम्। एवं मीमांसा दर्शने प्रमुख सिद्धान्तरूपेण मायावादः परिदृश्यते। तदनन्तरं यदा वेदान्त दर्शनं कथम् उपस्थापयामि, वेदान्त दर्शने दशसंख्यक सम्प्रदायाः सन्ति। ते यथा अद्वैत वेदान्त दर्शनं, द्वैत वेदान्त दर्शनं, द्वैताद्वैत वेदान्त दर्शनं, विशिष्टाद्वैत वेदान्त दर्शनं, शुद्धाद्वैत वेदान्त दर्शनं, वीरविशिष्टाद्वैत वेदान्त दर्शनं, शिवविशिष्टाद्वैत वेदान्त दर्शनं, भेदाभेद वेदान्त दर्शनं, अभेदाभेद वेदान्त दर्शनं, अचिन्त्य भेदाभेद वेदान्त दर्शनम्। एवं च वेदान्त दर्शने अपि। पञ्च प्रमाणानि सन्ति। पुनश्च यदा नास्तिकदर्शनं कथामहम् उपस्थापयामि तत्र नास्तिकशिरोमणि एव चार्वाक। चार्वाकदर्शनस्य प्रणेता सुरगुरु बृहस्पति। चार्वाकदर्शनस्य अपि नामान्तरम् अस्ति। केचन कथयन्ति तत्र लोकायतदर्शनं, बाहस्पतिदर्शनं, पाषाण्डदर्शनं, परन्तु चार्वाकदर्शने एकमेव प्रमाणं प्रत्यक्षं। चार्वाकदर्शनस्य प्रमुखसिद्धान्त स्वभाववाद। अपि च यदा जैनदर्शनं कथाम तत्र आलोचयामः, जैनदर्शने प्रणेता भवति आचार्य महावीरजिन। जैनदर्शने प्रमाणं द्विविधम्। एवं च जैनदर्शने प्रमुख सिद्धान्त स्याद्वाद यदा सप्तभङ्गी नयोपि तत्र आलोच्यते। सप्तरूपेण कार्यविन्यास सप्तभङ्गी नीयते परिच्छिद्यते अनेन इति नयः, सप्तभङ्गी नय विषये अपि तत्र आलोचितमस्ति। अनन्तरं यदा बौद्धदर्शनं कथाम् उपस्थापयामि, बौद्धदर्शने प्रणेता भवति आचार्य गौतम बुद्ध। बौद्धदर्शने प्रमाणं द्विविधं, प्रत्यक्षम् अनुमानं। पुनश्च बौद्धदर्शने प्रमुख सिद्धान्तरूपेण प्रतिभाति क्षणभङ्गुरवाद। एवं च बौद्धदर्शने चत्वारः सम्प्रदायाः सन्ति, ते यथा वैभाषिक सम्प्रदाय बाह्य प्रत्यक्षवादी, सौत्रान्तिक सम्प्रदाय बाह्य अनुमेयवादी, योगाचार सम्प्रदाय विज्ञानवादी, माध्यमिक सम्प्रदाय शून्यवादी। एवं बौद्धदर्शने चत्वारः आर्यसत्यानि अपि सन्ति, ते बौद्धदर्शनमाध्यमेन सर्वे क्षणिकं क्षणिकमपि तत्र वर्णितमस्ति। एवं भावेन भारतीय दर्शनशास्त्रे सांख्य, योग, न्याय, वैशेषिक, मीमांसा, वेदांत एवं नास्तिक दर्शन अपि चार्वाक, जैन, वैभाषिक, सौत्रांतिक, योगाचार, माध्यमिक सम्प्रदायाः सन्ति। एवं भावेन सम्यक्तया तत्र आभासी माध्यमेन दर्शनशास्त्र वयं पठामः। दर्शनशास्त्रे आत्मतत्त्व साक्षात्कार निमित्तं गूढरहस्यमस्ति, तत् आस्वादयामः इति उक्त्वा अहं सर्वेषां कृते मङ्गलं भवतु, शुभं भवतु, धन्यवादः।